दशकं 83 पौण्ड्रकवधं विविधवधं रामेध गोकुलगदे प्रमदा प्रसक्ते हूदानुपेतयमुना दमने मदान्धे स्वैरं समारमदि सेवकवादमूढो दूतं न्ययुङ्क्त तव पौण्ड्रकवासुदेवः नारायणोऽहमवतीर्ण इहास्मि भूमौ दत्से किल त्वमपि मामकलक्षणानि उत्सृज्य तानि शरणं व्रजमामिति त्वां दूतो जगाद सकलैर्हसितः सभायां दूतेथ यादवदि यादवसैनिकैस्त्वं यादो ददर्शितवपु किल पौण्ड्रकीयं तापेन वक्षसि कृताङ्गमनल्पमूल्य श्रीकौस्तुभं मकरकुण्डलपीतचेलं कालायसं निजसुदर्शनमस्यतोऽस्य कालानलोत्कर किरेण सुदर्शनेन शीर्षं चकर्तित ममर्दित चास्य सेनां तन्मित्रकाशिप शिरोऽपि चकर्थकाश्यां जाल्येन बालक गिरापि किलाहमेव श्रीवासुदेव इति रूढमधिश्चिरं सह सायुज्यमेव भवदैक्य धिया गदोऽभूत् को नाम कस्य सुकृतं कथमित्यवेयात् काशीश्वरस्य तनयोध सुदक्षिणाख्यः शर्वं प्रपूज्य भवते विहिताभिचारः कृत्यानलं कमपि बाणरणादिभीतैः भूतैः कथञ्चन वृतैः सममभ्यमुञ्चत् तालप्रमाणचरणामखिलं दहन्तीं कृत्यां विलोक्य चकितैः कथितोऽपि पौरैः द्यूतोत्सवे किमपि नो चलितो विभो त्वं पार्श्वस्थमाशु विससर्जितकालचक्रम् अभ्यापतत्यमिदधाम्नि भवन्महास्त्रे हा हेदि विद्रुतवती खलु घोरकृत्या रोषासु दक्षिणमदक्षिणचेष्टितं तं पुप्लोष चक्रमपि काशीपुरीमधाक्षीत् स खलु विविधो रक्षोघाते कृतोपकृतिः पुरा तव तु कलया मृत्युं प्राप्तुं तदा खलदां गतः नरकसजीवो देशक्लेशं सृजन् नगरान्तिके झटिति हलिना युध्यन्नद्धाः पपात तलाहतः साम्बं कौरव्यपुत्री हरणनियमितं सान्त्वनार्थी कुरूणां यादस्त्वद्वाक्य रोषाधृत करिनगरो मोचयामास रामः ते घात्या पाण्डवेयैः इति यदुपृतनां नामुजस्त्वं तदानीं तं त्वां दुर्बोधलीलं पवनपुरपदे तापशान्त्यै निषेवे गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन् नमस्ते।